द्वितीयस्कन्धः अतः पञ्चमोऽध्यायः. 5th chapter from श्लोका 26. नभसोत विकुर्वाणात् अभूत् स्पर्शगुणो निलः परान्वयात् शब्दवांश्च प्राण ओजसहो बलम् नभसोत विकुर्वाणात् अभूत् स्पर्शगुणो निलः भजोरपि विकुर्वाणात् कालकर्म स्वभावः 26வது श्लोकम्. नभसोत विकुर्वाणात् अभूत् स्पर्शगुणो निलः नभसोद विकुर्वाणात् अपूपर्शगुणो निलः नभसोद विकुर्वाणात् अपूपर्शगुणो निलः परान्वयात् शब्दवांश्च प्राण ओजसहो बलम् परान्वयात् शब्दवांश्च प्राणवोजसहो बलम् परान्वयात् शब्दवांश्च प्राणवोजसहो बलम् नभसोद विकुर्वाणात् अभूत् स्पर्शगुणो निलः परान्वयात् शब्दवांश्च प्राणवोजसहो बलम् वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्श शब्दवत् तेजसस्तु विकुर्वाणात् आसीदम्भोरसात्मकम् तेजसस्तु विकुर्वाणात् आसीदम्भोरसात्मकम् तेजसस्तु विकुर्वाणात् आसीदम्भोरसात्मकम् रूपवत् स्पर्शवच्चाम्बः घोषवच्च परान्वयात् रूपवत् स्पर्शवच्चाम्बः घोषवश्च परान्वयात् रूपवत् स्पर्शवच्चाम्बः घोषवच्च परावयात् तेजसस्सु विकुर्वाणात् आसीदम्भोरसात्मकम् रूपवत् स्पर्शवच्चाम्बः घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणात् अम्भसो गन्धवानभूत् विशेषस्तु विकुर्वाणात् अम्भसो गन्धवानभूत्
हरान्वयाद् रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश वैकारिकान् मनोजज्ञे देवा वैकारिकादश वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वातार्कः प्रचेतोऽश्वि वह्नीन्द्रोपेन्द्रमित्रकाः दिक्वातार्कप्रचेदोऽश्वि वह्नीन्द्रेन्द्रमित्रकाः वह्नीन्द्रोपेन्द्रमित्रकाः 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 दिक्वादार्कप्रचेदोऽश्वि वह्नीन्द्रोपेन्द्रमित्रकाः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिक्वातार्कप्रचेदोऽश्वि वह्नीन्द्रोपेन्द्रमित्रकाः तैजसा तु विकुर्वाणात् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिः बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वद्घ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते संगता भावा भूतेन्द्रियमनो गुणाः यदैन्दे संगदा भावा भूतेन्द्रियमनोगुणाः यदैते संगदा भावा भूतेन्द्रियमनोगुणाः यदा यतन निर्माणे न शेकुर्ब्रह्मवित्तम यथा यतन निर्माणे न शेकुर्ब्रह्मवित्तम यथा यतन निर्माणे न शेकुर्ब्रह्मवित्तम यदैते संगदो भावा भूतेन्द्रियमनोगुणाः यदा यतन निर्माणे न शेकुर्ब्रह्मवित्तम तदा संहत्य च अन्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय च उभयं ससृजुर्ह्यदः
वर्षभूगसहस्रान्ते तदण्डमुदकेशयम् वर्षभूगसहस्रान्ते तदण्डमुदकेशयम् वर्षभूगसहस्रान्ते तदण्डमुदकेशयम् कालकर्म स्वभावस्तः जीवो जीवमजीवयत् कालकर्म स्वभावस्तः जीवो जीवमजीवयते कालकर्म स्वभावस्तः जीवो जीवमजीवयते वर्षपूकसहस्रान्ते तदण्डमुदकेशयम् कालकर्म स्वभावस्तः जीवो जीवमजीवयते स एव पुरुषस्तस्मात् अण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाहुक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः षड्ढ्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः कट्यादिभिरधः सप्त सप्तोर्ध्वं जगनादिभिः सप्त्यार्तिभिरधः सप्त कट्यादिभिरधः सप्त कट्यादिभिरधः सप्त सप्तोर्ध्वं जगदादिभिः कट्यादिभिरधः सप्त सप्तोर्ध्वं जगदादिभिः वस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जगनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रनेतस्य बाहवः पूर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः भूर्लोककल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः भूर्लोककल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः तदा स्वर्लोक उरसा महर्लोको महात्मनः तदा स्वर्लोक उरसा मगर्लोको महात्मनः हृदा स्वर्लोक उरसा महर्लोको महात्मनः भूलोककल्पितः पद्भ्यां
भुवर्लोकोऽस्य नाभिदः हृदा स्वर्लोक उरसा मगर्लोको महात्मनः ग्रीवायाञ्जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां च तलं क्लिप्तम् ऊरुभ्यां वितलं विभोः तत्कट्यां चातलं कृप्तम् ऊरुभ्यां विदलं विभोः तत्कट्यां चादलं तृप्तं ऊरुभ्यां विदलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलम् जानुभ्यां सुदलं शुद्धं जङ्घाभ्यां तु तलातलं जानुभ्यां सुदलं शुद्धं जङ्घाभ्यां तु तलातलं तत्कट्यां चादलं कृप्तम् ऊरुभ्यां विदलं विभोः जानुभ्यां सुदलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रबदाभ्यां रसातलम् पातालं पादतलत इति लोकमयः पुमान् कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभिदः भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभिदः स्वर्लोककल्पितो मूर्ध्ना इति वा लोककल्पना स्वर्लोककल्पितो मूर्ध्ना इति वा लोककल्पना स्वर्लोककल्पितो मूर्ध्ना इति वा लोककल्पना भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभिदः स्वर्लोककल्पितो मूर्ध्ना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पंचमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेत सद्गुरुनाथ महाराज की जय।